स्वस्ति वेन्धानां स्तनुवंबुषे मामक्षन्तमन्ना अभिचन्द्रावर्तमेनो हिरण्यगर्भगर्भस्थं हेमबीजं विभावसु अनन्तकोटिपुण्यफलितं मतः शान्तिं प्रयच्छ मे। ॐ शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो भवतु माम् अवतु वक्तारम् अवधातारम् अवस्तोतारम्। ॐ शान्ति शान्ति शान्तिः। दीपाराधनानि कृत्वा दीपाराधन मुहूर्तस्तु शुभ मुहूर्तोस्तु नमः। उद्वेप्यस्व जातवेदो भग्नं निरुरुतिं ममावशो कुक्षमक्षमावः जीवनं जदिशो दशावों दीपराजाय विद्महे महादेवाय धीमहि तन्नो जगज्जुत्वा नमस्करोमि। आचम्याच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः। ॐ मधुसूदनाय ॐ भूं भुवः भूं सुवः भूं महः भूं जनः भूं तपः भूं सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। मा भूत्योतिरसो अमृतं ब्रह्मभूर्भुवस्सु वरो। श्री भगवताज्ञया भगवत्कैंकर्यार्थं श्री गोविंद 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 श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मत्रोद्भवस्य सुमंत रेड्डी नामधेयस्य तद्धर्मपत्नी राधिका नाम्नी प्रथमपुत्रिकस्य धान्विका नाम्नी सह कुटुम्बानां सभान्दवानां दाम्पत्यो आयुष्याभिरारोग्य ऐश्वर्या अभिवृद्धि सिद्ध्यर्थं यजमानस्यां तत्पुत्रिकस्य अन्नपूर्णा देवतानुग्रहेण सिद्ध्यर्थं श्री महान्नपूर्ण देवतानुग्रहेण सिद्ध्यर्थे प्रातःकाले यजमानस्यां संकल्पित प्रकारेण श्री महालक्ष्मी गणाधिपति देवतानुग्रहेण सिद्ध्यर्थे दिव्य संकल्प पठनानि कृत्वा इति संकल्पयित्वा नमस्कारं చేసుకొని क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं आध्यात्मिक आधिदैविक आधिबौद्धिक तापत्रय अन्नपूर्ण देवता अनुग्रहेण सिद्ध्यर्थे अन्नप्राशन महोत्सवे कर्मणि अद्य दिवसे प्रातःकाले फल प्राप्ति सिद्धिरस्तु। मम गृहे समस्त धनकनक वस्तुवाहन धेनुकांचन पुत्र पौत्राभि अभिवृद्धि सिद्धिरस्तु। यजमानस्यां तत्पुत्रिकस्य धान्विका नाम्नी अन्नपूर्णा देवतानुग्रहेण सिद्ध्यर्थे यजमानस्यां संकल्पित प्रकारेण आयुष्याभिरारोग्य ऐश्वर्याभिवृद्धि सिद्ध्यर्थे दिव्य संकल्प पठनानि कृत्वा इति संकल्पयित्वा यजमानस्य कलशाराधनानि कृत्वा कलशोपरि गन्धालङ्करणानि विलिप्य कलशोपरि अक्षतोदकं निकीर्य कलशमध्ये अक्षतानि मृभ्यर्च कलशमध्ये पुष्पाणि मृभ्यर्चयेत् कलशमध्ये पुष्पाणि मृभ्यर्च। ॐ अस्तं निधाय ॐ मापो वाजगुं सर्वं विश्वाभूतान्याव प्राणावापो वशमापोन्नमापो सम्राडापो विराडाप स्वराडाप छन्दागुस्यापो ज्योतिगुस्यापो जिजोगुस्यापो सत्यमापो आपोन्नमापो सर्वा देवतापो भूर्भुवस्वरापवो। आत्मानं सम्प्रोक्ष्य द्रव्यशुद्धिं कृत्वा बिम्बशुद्धिं कृत्वा स्थलशुद्धिं कृत्वा
देहे स्थितिन्यासानिं दत्वा प्रथमतः श्रीमन्महागणाधिपति देवताभ्यो नमः प्रार्थना पूर्वक नमस्कारान् कृत्वा शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यस्यद्भिरदवक्त्राभ्या पारिषद्या परश्यतं विघ्नं निघ्नं ते सततं विश्वक्सेनं तमाश्रयेत् ओम नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोधराय जयकदंताय विघ्नविनाशिने शिवसुताय महावरसिद्धिविनायक स्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थे इति अक्षतानि समर्पयामि पुष्पाणि समर्पयामि अष्टजोः अर्घ्यं समर्पयामि पादयो पाठ्यं समर्पयामि श्रीमन्महागणाधिपति देवताभ्यो नमः पादयो पाठ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकार्थो वस्त्रांगत्वेन अक्षतानि समर्पयामि अलंकरणार्थो गंधं समर्पयामि अलंकरणार्थो पुष्पाणि समर्पयामि अलंकरणार्थं कुंकुमादि परिमलद्रव्याणि समर्पयामि हरिद्राविलेपनं समर्पयामि यज्ञोपवीतांगत्वेन अक्षतानि समर्पयामि अधः पुष्पैः पूजयामि नमः ओम गजगन्निकाय नमः ओम लंबोदराय नमः निकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्रार्णाय नमः ओम गजाननाय नमः वक्रतुंडाय नमः ओम दूर्वकर्णाय नमः ओम निरंबाय नमः ओम स्कंधपूर्वजाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम दैत्यमारुताय नमः ओम द्विमुखाय नमः ओम प्रमुखाय नमः ओम सुमुखाय नमः ओम सुप्रतिष्ठाय नमः ओम दर्पनेत्राय नमः ओम मूषिकवाहनाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम दैत्यमारुताय नमः ओम विमुखाय नमः ओम प्रमुखाय नमः ओम सुमुखाय नमः ओम सुप्रतिष्ठाय नमः ओम दर्पनेत्राय नमः ओम मूषिकवाहनाय नमः ओम सिद्धिबुद्धिप्रदायकाय श्रीमन्महागणाधिपति देवताभ्यो नमो नमः दिव्य चरणारविंदो दिव्य अर्चनानि समर्पयामि समप्रभा निर्विघ्नं कुर्मे देव सर्व कार्येषु सर्वदा श्रीमन्महागणाधिपति देवताभ्यो नमः धूपमाग्रापयामि नैवेद्यं कृत्वा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम ध्यानाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि अस्तो पादो प्रक्षालनं समर्पयामि ताम्बूलं समर्पयामि पूगे बलेश्य कर्पूरे राघवल्लेद्धरेयुतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगुच्छतां ताम्बूलानि समर्पयामि मंगलनीराजनं कृत्वा नमस्करोमि यजमानस्यां जन्मनक्षत्रे संप्राप्ते सूर्य पूजांच कारयेतु सूर्यध्यानं प्रवक्ष्यामि मम पुत्रिकस्य आत्मा पीड निवारण सिद्धिरस्तु सूर्याय नमः सूर्यग्रहं आवाहयामि स्थापयामि पूजयामि अधनंतरे चंद्राय नमः ओम अग्निं दूतं वृणीमहे भूतारं विश्ववेदसो अस्य यज्ञस्य सुकृतं ओम माप्यायस्व समे विश्वतस्तोमवृष्टिजो भवावाचस्सजङ्गते यजमानस्यां जन्मनक्षत्रे परिपूर्णः श्रीमहान्नपूर्णा देवता प्रीत्यर्थे यजमानस्य समस्तरोगपीडनिवारणार्थं चन्द्रग्रहम् आवाहयामि स्थापयामि पूजयामि चन्द्र अरिष्टेतु संप्राप्ते चंद्र पूजांच कारयेतु चंद्रध्यानं प्रवक्ष्यामि मम पुत्रिकस्य रोग निवारण सिद्धिरस्तु
चंद्राय नमः ओम उद्भुत्यस्याग्ने प्रतिजागुक्षेना श्रुते धामजिञ्ज ओम इदं विष्णुर्विचक्रमे त्रेधा निधते पदं समूढमस्य वागुंसुरे ओम भद्रं कर्णे विष्णुनुयाम देव भद्रं पश्येमाक्षवीर्यजित्रा स्थिरैरङ्गैः सुष्ठेतु सम्प्राप्ते बुध पूजां च कारयेतु बुधध्यानं प्रवक्ष्यामि मम पुत्रिकस्य बुधाय नमः बुधग्रहाधिपति देवता प्रीत्यर्थे यजमानस्य सद्बुद्धि प्रसाद सिद्ध्यर्थे कुजग्रहाधिपति देवताभ्यो नमो नमः ओम इदं विष्णुर्विचक्रमे त्रेधा निधते पदं समूढमस्य वागुंसुरे दिव्य कुजग्रहाधिपति देवताभ्यो नमः सांगं च कारयेतु कुजध्यानं प्रवक्ष्यामि मम पुत्रिकस्य धान्विका नाम नक्षत्र दोष परिहार सिद्धिरस्तु कुजाय नमः कुजग्रहं आवाहयामि स्थापयामि पूजयामि अधनन्तरे बृहस्पतये नमो नमः ओम बृहस्पते अतियधर्यो अधुमद्रुवादिनेषु ओम इदं विष्णुर्विचक्रमे त्रेधा निधते पदं समूढमस्य वागुंसुरे बृहस्पतये परिवार समेतो बृहस्पतिग्रहं आवाहयामि यजमान ध्यानं प्रवक्ष्यामि मम पुत्रिकस्य अखंड विद्या विनेत सरस्वती हयग्रीव कृपा कटाक्ष सिद्धिरस्तु पुत्र पीड ऋण पीड विमोचन सिद्धिरस्तु बृहस्पतये नमो नमः बृहस्पतिग्रहं आवाहयामि स्थापयामि पूजयामि ओम शुक्रं दे अन्यद्विषदं दे अन्यद्विषरूपे अहनीयः ज्योतिरासीत् शुक्रग्रहाधिपति देवताभ्यो नमः देवता प्रतिदेवता सहित शुक्रग्रहं आवाहयामि स्थापयामि पूजयामि यजमानस्य जन्म नक्षत्र परिपूर्णः जातकस्य समस्त अन्नपूर्णा देवताभ्यो नमः शुक्रग्रहाधिपति देवता प्रीत्यर्थे शुक्रग्रहं आवाहयामि स्थापयामि पूजयामि చెప్పండి శుక్ర అరిష్టేతు సంప్రాప్తే శుక్ర పూజాంచ కారయేతు శుక్రధ్యానం ప్రవక్ష్యామి మమ పుత్రికస్య జన్మ లగ్న పరిపూర్ణ దోష పరిహార సిద్ధిరస్తు శుక్రాయ నమః శుక్రగ్రహం ఆవాహయామి స్థాపయామి పూజయామి అధనంతరే శనీశ్వరాయ నమః ओम शमग्निरग्निविष्करश्चन्नस्तवतु सूर्यः शंवातो वात्परतान्विः विना वेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश ग्रहाणां अरिष्टः स्थानेषु शुभफल उन्नत सिद्धिरस्तु शनीश्वराय नमः अधनंदरे राहवे नमो नमः ओम गजाननचित्र आभुवधूति सदा वृद्धसखा कया केत्वा अरिष्टेतु संप्राप्ते केतु पूजांच कारयेतु केतुध्यानं प्रवक्ष्यामि मम समस्त परमेश्वर अन्नपूर्ण अनुग्रहेण सिद्धिरस्तु केतवे नमो नमः केतुगणाधिपति देवता प्रीत्यर्थे यजमानस्यां तत्पुत्रिकस्य जन्मराशे जन्मवशातेजे ग्रहाणां समस्त दोष परिहार सिद्ध्यर्थे प्राचीन सिद्धार्थे आदित्याद्रवग्रह अत्यन्तानुकूल्यत फल सिद्धिरस्तु तथास्तु आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमो नमः आदित्याय सोमाय मंगलाय बुधाय गुरु शुक्र शनिभ्यश्च राहवे केतवे नमो नमः अर्घ्यवाद्याय आदित्याद्रवग्रहाधिपति देवताभ्यो नमः अन्नपूर्ण देवता प्रीत्यर्थे मंडप मध्ये अन्नपूर्णायै नमो नमः पुनरेव वरुणं पितरमपहसारा शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि
ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः अन्नं प्राणे दिवसे अन्नाध्ये विकल्ममा विभूतानि जायन्ते अन्नकुं राज्यमदीयन्ते तद्विज्ञाय पुनरेव वरुणं पितरमपहसार अधीति भगवो ब्रह्मेति स्वकुम्भोवाच तपसा ब्रह्मविदित्यादस्य अन्नं प्राणे दिवसे अन्नाध्ये विकल्ममा विभूतानि जायन्ते अन्नकुं राज्यमदीयन्ते तद्ब्रह्माणां बृहस्पते देवानाम् अतियधर्यो संकाशात् मुच्यवे पापं संकाशात् अभिमन्यो देवानां कृण्वन्तु देवानां समभ्ययते श्रीमः अन्नपूर्णायै नमो नमः अन्नपूर्णदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थे अक्षतानि समर्पयामि अन्नपूर्णदेवताभ्यो नमः हस्तयोर्घ्यं समर्पयामि पादयो पाद्यं समर्पयामि खेयाचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि महीं देवीं वाजमध्याजगो शृण्वन्तु स्त्रीणान्नमदस्य गोपा पुण्याहमस्तु केवलः अमृतमस्तु अमृतमस्तु अमृतोपस्तरणमसि ओम प्राणाय स्वाहा ओम उदानाय स्वाहा ओम ज्ञानाय स्वाहा ओम धानाय स्वाहा समानाय स्वाहा ओम ब्रह्मणे स्वाहा अन्नपूर्णदेवताभ्यो नमः फलं निवेदनानि कृत्वा आनन्दकर्पूरमङ्गलनीराजनं समर्पयामि नमस्कारं कृत्वा नमस्करोमि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै विद्महे श्रीभूसत्यै धीमहि तन्नो नीला प्रचोदयात् अन्न अन्नाद्यैविकल्ममा विभूतानि जायन्ते अन्नघुं राज्यमदीयन्ते तद्विज्ञाय पुनरेव वरुणं पितरमुपहसार अधीति भगवो ब्रह्मेति स्वकुम्भोवाच तपसा ब्रह्मराज्यैविकल्ममा विभूता निजायन्ते अन्नघुं मधीयन्ते तद्विज्ञाय पुनरेव वरुणं पितरमुपहसार अधीति भगवो ब्रह्मेति स्वकुम्भोवाच तपसा ब्रह्म Shri Shankara Sudhamana
చందమామ బంగారు పాపై వచ్చేనమ్మ సాగరమాయే సంబరమే స్వాగతమాయే సంతసమే నాలోని ప్రేమ ప్రతిరూపమే ఈ ఇంట తానే సిరిదీపమే ఆకాశంలోని చందమామ బంగారు పాపై వచ్చేనమ్మా సాగరమాయే సంబరమే స్వాగతమాయే సంతసమే నాలోని ప్రేమ ప్రతిరూపమే ఈ ఇంట తానే సిరిదీపమే నీలమంతా ఉంగరం చేసి ఇస్తా ఊరేగిస్తా సాగరం పొంగులన్నీ గవ్వల గౌను చేస్తా గారాం చేస్తా తెల్లని ఏనుగుపై నా పాపని ఎక్కిస్తా చిలకలు హంసలని ఆడేందుకు రప్పిస్తా హరివిల్లే కాగా ఉయ్యాలనే కోయిలలే పాడే నా జోలలే బొమ్మలుగా మారే ఆ చొక్కలే దిష్టంతా తీసి నలు దిక్కులే అడుగేసి తీస్తే హంస జోడి పులుపుల్లో తానే కూచిపూడి చిరునవ్వులోన శ్రీరమణి మారాము చేసే బలమణి ఆకాశంలోని చందమామ బంగారు పాపై వచ్చినమ్మా సాగరమాయే సంబరమే స్వాగతమాయే సంతసమే నాలోని ప్రేమ ప్రతిరూపమే ఈ ఇంట తానే సిరిదీపమే గుమ్మడి గుమ్మడి ఆడిందంటే అమ్మాడి డాడీ ఊపిరిలో మురిసే కూచిపూడి చిందాడి చిందాడి తుళ్ళిందంటే చిన్నారి మమ్మీ చూపుల్లో చూడు ఎంత వేడి వద్దంటే వినదే పగలంతా ఆడి పాడి ముద్దైన తినదే పరిగెత్తే పైడి లేడి చిలకల్లే చెవిలో ఎన్నో సులాడి పడుకోదే 12 ఏం చేయాలి
గుమ్మాడి గుమ్మాడి ఆడిందంటే అమ్మాడి డాడీ ఊపిరిలో మురిసే కూచిపూడి. ఎన్నెన్నో ఆశలతో పెంచానమ్మ గుండెల్లో, ఎన్నెన్నో ఆశలతో పెంచానమ్మ గుండెల్లో, నువ్వే నా కలలన్నీ పెంచాలే నీ కన్నుల్లో. నా తల్లివి నువ్వో నీ తండ్రిని నేను, ఎవరినెవరు లాలిస్తున్నారో చిత్రంగా చూస్తుంటే నీ కన్నెల్లి పొంగిందే ఆ చూపుల్లో పాలవెల్లి. గుమ్మాడి గుమ్మాడి ఆడిందంటే అమ్మాడి డాడీ ఊపిరిలో మురిసే కూచిపూడి. వర్షంలో తడిసొచ్చి హరే హై అనుకుందామా, వర్షంలో తడిసొచ్చి హరే హై అనుకుందామా. రేపుదయం జలుబొచ్చి హాచి హాచి అందామా. ఓ వంక నీకు ఓ వంక నాకు ఆవిరి పడుతూనే మీ మమ్మీ హై పిచ్ లో మ్యూజిక్ కల్లే తిడుతుంటుందే. మన తుమ్ములు డ్యూయెట్ కల్లే వినపడుతుంటే. గుమ్మాడి గుమ్మాడి ఆడిందంటే అమ్మాడి డాడీ ఊపిరిలో మురిసే కూచిపూడి. పొద్దంటే వినదే పగలంతా ఆడి పాడి, ముద్దైన తినదే పరిగెత్తే పైడి లేడి. చిలకల్లే చెవిలో ఎన్నో సులాడి, పడుకోదే పన్నెండైనా ఏం చెయ్యాలి. స్వర్గమే నేలపై వాలినట్టు, నింగిలోన తారలే చేతిలోకి జారినట్టు, గుండెలోన పూలబాన కురిసినట్టుగా ఎంతో ఫన్ ఎంతో ఫన్. నెమలికే పాటలే నేర్పినట్టు కోయిలమ్మ కొమ్మపై కూచిపూడి ఆడి